अथैकोनषष्टितमोऽध्यायः राजोवाच यताहतो भगवता भौमो येन च धास्त्र्यः निरुद्धायेत दाचक्ष्व विक्रमं शार्ङ्गधन्वनः श्रीशुक उवाच इन्द्रेण हृतच्छत्रेण हृतकुण्डलबन्धुना हृतामराद्रिस्थानेन ज्ञापितो भौमचेष्टितं सभार्यो गरुडारूढः प्राग्ज्योतिष्यपुरं ययो गिरे दुर्गये शस्त्रदुर्गैर्जलाग्न्यनिलदुर्गमम् मुरपाशायुतै घोरैर्दृढै सर्वत आवृतम् गदयानिर्बिभेदाद्रेन् शस्त्रदुर्गाणि सायकैः चक्रेणाग्निं जलं वायुं मुरपाशांस्तथासिना शङ्कनादेन यन्त्राणि हृदयाणि मनस्विना प्राकारं गदया गुर्व्या निर्बिभेद गदाधरः पाञ्चजन्यध्वनिं श्रुत्वा युगान्ताशनि भीषणं मुरशयान उत्तस्थो दैत्ये पञ्चशिराजलात् त्रिशूलमुद्यम्य सुदुर्निरीक्षणो युगान्तसूर्यानलरोचिरुल्बणः ग्रसं स्त्रिलोकीमिव पञ्चभिर्मुखैरभ्यद्रवत्तार्क्ष्य सुतं यतो रगः आभिध्यशूलं तरसा गरुत्मते निरस्य वक्त्रैर्व्यनदत्स पञ्चभिः सरोदसी सर्वदिशान्तरं महान् आपूरयन्नण्डकटाहमावृणोत् तदापतद्वै त्रिशिखं गरुत्मते हरिश्शराभ्यामभि नस्त्रिधौजसा मुखेषु तं चापि शरैरताडयत् तस्मै गदां सोऽपि रुषाभ्यमुञ्चत तामापतन्तीं गदया गदां रुधे गदाग्रजो निर्बिभेद सहस्रधा उद्यम्य बाहूनभिधावतोजितः शिरांसि चक्रेण जहारलीलया व्यसुपपाताम्भसि कृत्तशीर्षो निकृत्तशृङ्गोद्रेरिवीन्द्रतेजसा तस्यात्मजा सप्त पितुर्वधातुराः प्रतिक्रियामर्षजुषस्समुद्यताः ताम्रोऽन्तरिक्षश्रवणो विभावसुर्वसुर्नभस्वानरुणश्च सप्तमः पीठं पुरस्कृत्य चमुपतिं रुधे भौमप्रयुक्ता निरगन्धृतायुधाः पायुञ्जता साध्य शराणसीन्गदाः शक्त्युर्हृष्टिशूलान्यजितेरुषोल्बणाः तच्चस्रकूटं भगवान् स्वमार्गणैर्
अमोघवीर्यस्तिल शश्च कर्तः तान् पीठमुख्यान् नयद्यमक्षयम् निकृत्तशीर्षोरुभुजाङ्घ्रिवर्मणः स्वानीकपानच्युतचक्रसायकै तथा निरस्ता नरकोधरासुतः निरीक्ष्य दुर्मर्शन आश्रवन्मदैर्गजैपयोधिप्रभवैर्निराक्रमात् दृष्ट्वा सभार्यं गरुडोपरिस्थितम् सूर्योपरिष्टात् सतडिद्घनं यथा कृष्णं स तस्मै व्यसृजच्चतग्निं योधाश्च सर्वे युगपत्स्म विव्यदुः तद्भौमसैन्यं भगवान् गदाग्रजो विचित्रवाजैर्निशितै शिलेमुखैः निकृत्तबाहूरुषेरोद्रविग्रहं चकार तर्ह्येव हताश्वकुञ्जरम् यानि योधये प्रयुक्तानि शस्त्रास्त्राणि कुरुद्वः हरिस्तान्यच्चिनत्तीक्ष्णैः शरैरेकैकशस्त्रिभिः ऊह्यमाण सुपर्णेन पक्षाभ्यां निघ्नता गजान् गरुत्मता हन्यमानास्तुण्डपक्षनकैर्गजाः पुरमेवाविषन्नार्ता नरको युध्यत दृष्ट्वा विद्रावितं सैन्यं गरुडेनार्दितं स्वकम् तं भौमप्राहरच्चक्त्या वज्रप्रतिहतो यतः नाकम्पततया विद्धो मालाहत इव द्विपः शूलं भौमोच्युतं हन्तुम् आददे वितत्तोद्यमः तद्विसर् गात्पूर्वमेव नरकस्य शिरोहरिः उपाहरद्गजस्तस्य चक्रेण क्षुरनेमिना सकुण्डलं चारु किरीटभूषणं भवौ पृथिव्यां पतितं समुज्ज्वलत् हाहेति साध्वितृषयः सुरेश्वरा माल्यैर्मुकुन्दं विकिरन्त ईडिरे ततश्च भूकृष्णमुपेत्य कुण्डले प्रतप्तजाम्बूनदरत्नभास्वरे स वै जयन्त्यावनमालयार्पयत् प्राचेतसं छत्रमथो महामणिम् हस्तौषीधत विश्वेशम् हस्तौषीधत विश्वेशम् देवी देववरार्चितम् प्राञ्जलिप्रणता राजन् भक्तिप्रवणया धिया भूमिरुवाच नमस्ते देवदेवश शङ्खचक्रगदाधर भक्ते चोपात्तरूपाय परमात्मन्नमोऽस्तु ते नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्ग्रये नमो भगवते तुभ्यं
वासुदेवाय विष्णवे पुरुषायादिबीजाय पूर्णबोधाय ते नमः अजाय जनयित्रेस्य ब्रह्मणे नन्तशक्तये परावरात्मन् भूतात्मन् परमात्मन् नमोस्तुते त्वं भै विश्रुक्षो रज उत्कटं प्रभो तमो निरोधाय बिभर्ष्य संवृतः स्थानाय सत्वं जगतो जगत्पते कालप्रधानं पुरुषो भवान् परः अहं पयो ज्योतिरतानिलो नभो मात्राणि देवा मन इन्द्रियाणि कर्ता महानित्य किलं चराचरं त्वय्यद्वितीये भगवन्नयं भ्रमः तस्यात्मजोऽयं तव पादपङ्कजं भीतप्रपन्नार्थे हरोपसादितः तत्पालयैनं कुरु हस्तपङ्कजं शरस्य मुष्याखिल कल्मषापहम् श्रीशुक उवाच इति भूम्यार्थितो वाग्भिर्भगवान् भक्ति नम्रया दत्त्वा भयं भौमगृहं प्राविशत् सकलर्धिमत् तत्र राजन्य कन्यानां षट्सहस्राधिकायुतं भौमाहृतानां विक्रम्य राजभ्यो ददृशे हरिः तं प्रविष्टं स्त्रियो वीक्ष्य नरवीरं विमोहिताः मनसा वव्रिरे भीष्टं पतिं दैवोपसादितं भूयात् पतिरयं मह्यं धाता तदनुमोदताम् इति सर्वा पृथक्कृष्णे भावेन हृदयं दधुः ताप्राहीनो द्वारवते संमृष्टविरजोऽम्बराः नरयाणैर्माकोशान् रताश्वान् द्रवीणं महत् ऐरावत कुले भांश्च चतुर्दन्तांस्तरस्विनः पाण्डुरांश्च चतुष्षष्टिं प्रेषयामास केशवः गत्वा सुरेन्द्रभवनं दत्त्वादित्यै च कुण्डले पूजितस्त्रिदशेन्द्रेण सहेन्द्राण्या च सप्रियः चोदितो भार्ययोत्पाट्य पारिजातं गरुत्मती आरोप्य सेन्द्रान् विबुधान् निर्जित्योपानयत्पुरम् स्थापित सत्यभामाया गृहोद्यानोपशोभनः अन्वघोर्भ्रमरास्वर्गात् तद्गन्धासवलम्पटाः यया च आनम्य किरीटकोटिभिः पादौ स्पृशन्नच्युतमर्थसाधनं सिद्धार्थये तेन विगृह्यते महान् असुराणां च तमोधिगाढ्यताम् अथो मुहूर्त एकस्मिन् नानागारेषु धास्त्रियः यतोपायेमे भगवांस्तावद्रूपद्धरो व्ययः
गृहेषु तासामन पायत क्यक्रून् निरस्तसां यातीशयेष्वस्थितः रे मे रमाभिर्निज काम संप्लुतो यते तरो गार्ह कमेदि कांश्चरन् इत्तं समापतेमवाप्य पतिं स्त्रियस्ता ब्रह्मादयोऽपि न विदुः पदवीं यदीयाम् भेजुर्मुदा विरतमेदेतयानुराग आसावलोकनवसङ्गमजल्पलज्जाः प्रत्युद्गमासनवरार्हणपादशौच ताम्बूलविश्रमणवीजन गन्धमाल्यैः केशप्रसारशयनस्नपनोपहार्यैर्दासीशतापि विभोर्विदधुस्मदास्यम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पारिजातहरणनरकवधो नामैकोनषष्टितमोऽध्यायः।